पंचमुखी हनुमान जी का यह कवच मंत्र इतना शक्तिशाली है कि मात्र 2 मिनट भी बजा दिया तो शत्रु की शक्ति खत्म हो जाएगी। क्योंकि ये कोई साधारण मंत्र नहीं है भक्तों, बल्कि पांचों दिशाओं में रक्षा करने वाले पंचमुख हनुमान जी का वह दिव्य कवच है जो स्वयं हनुमान जी की उग्रतम शक्ति से जागृत होता है। इस मंत्र की ध्वनि जहां भी पहुंचती है वहां तंत्र, मंत्र, दुष्ट शत्रु और मायावी शक्ति कुछ नहीं बिगाड़ पाती है। अगर कोई गुप्त शत्रु आपके खिलाफ तंत्र साधना कर रहा है या कोई अपने अंदर बैठे क्रूर इरादों से आपकी उन्नति रोक रहा है, तो यह मंत्र उस शत्रु की पूरी ऊर्जा को निगल लेता है और उसे वहीं से नष्ट करना शुरू कर देता है। भक्तों, मान्यता है कि पंचमुख हनुमान जी का यह कवच न सिर्फ बाहरी शत्रु से रक्षा करता है, बल्कि आपके चारों ओर एक अग्निकवच भी रच देता है जिसके भीतर कोई भी नकारात्मक शक्ति प्रवेश नहीं कर सकती। यह मंत्र पाठ बजाकर सुनते ही आपके जीवन की छुपी हुई बाधाएं, बार बार आ रही विफलताएं और तंत्र मंत्र के बुरे इरादे स्वतः जलने लगेंगी। क्योंकि जहां पंचमुखी हनुमान जी का यह मंत्र पाठ हो, वहां किसी भी दुष्ट को टिकने की अनुमति नहीं है। भक्तों, अगर आप चाहते हैं कि शत्रु का प्रभाव सदा के लिए समाप्त हो जाए, तो हर दिन जब भी समय मिले हनुमान जी को स्मरण करते हुए इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुनिए और फिर देखिए कि किस प्रकार आपके जीवन से शत्रु समेत भय, शंका और सभी बाधाएं स्वतः विलीन हो जाती हैं। सच्ची श्रद्धा भाव से पूरा श्रवण करें। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्यप्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनाय तन्त्रभञ्जनाय चण्डरूपाय शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतों रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। पञ्चवक्त्रं महाघोरं रौद्रनादं भयङ्करं शूलपाणिं खड्गधारं मारयतुं रिपुं विभो। चन्द्रसूर्य प्रदीप्तं च यमदण्डं विनाशकं कपिर्वज्रायुधो वीरः शत्रुचर्मं विदारयेत्। ॐ हुरुं ऐं हुं फट् पञ्चवक्त्र हनुमते दुष्टविनाशनायो तन्त्रभञ्जनायो चण्डरूपायो शत्रुहन्त्रिणं रक्ष रक्ष स्वाहा। अगर यह मंत्र आपके हृदय को जरा सा भी शक्ति दिया है तो इसे लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजाएं भक्तों, ताकि हनुमान जी का अगला जागृत संदेश सीधा सबसे पहले आप तक पहुंचे। श्रद्धा रखें, धैर्य रखें और सही कर्म करते हुए हर संकट में हनुमान जी का यह दिव्य कवच मंत्र अपने साथ रखें। कोई भी दुष्ट शत्रु, कोई भी बाधा आपका मार्ग नहीं रोक पाएगी भक्तों।